श्री आदित्य कवचम्। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभम्। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभम्। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित सर्वाभरणभूषितं। सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय। सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्थिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु। सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित सर्वाभरणभूषितं। सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित सर्वाभरणभूषितं। सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित सर्वाभरणभूषितं। सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्तण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। इति श्री आदित्यकवचं सम्पूर्णम्।